अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बलात्कार हत्या प्रकरण विरुद्धं कोलकाता नगरे साम्प्रतं 7 दिनानि यावत् सभा प्रदर्शनाचरणेषु प्रतिबन्धादेशः। IMA इत्येतेन प्रधानमन्त्री तावत् हस्तक्षेपार्थं प्रार्थितः। अपरत्र सकले देशे चिकित्सकानां विरोधप्रदर्शनं तु जायमानमेव। अहमदाबादनगरे गृहमन्त्री अमित शाहः CAA इत्येतदन्तर्गतं शरणार्थिभ्यः संविधानं भारतीयनागरिकतां प्रयच्छेत्। तत्र गृहमन्त्री अनेकासां विकासपरियोजनानाम् अपि शिलान्यासम् उद्घाटनं च कर्तुं सिद्धः। नेपालस्य विदेशमन्त्रिपदासीना देउबा इत्यसौ 5 दिवसीय प्रवासे अद्य भारतम् आगच्छेत्। द्विपक्षीय सम्बन्धं सुदृढीकरणविषये स्यात् विशेषतः चर्चा। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य कुवैत प्रवासार्थं गन्तुं सिद्धः। तत्रत्य शीर्षनेतृत्वं सम्मिल्य क्षेत्रीयान्ताराष्ट्रीय प्रकरणेषु कुर्यात् असौ तत्र विमर्शम्। अथ रशियादेशे रिक्टर स्केल इत्येतस्य मानाङ्कने 7मितः अतितीव्रतापरः भूकम्पः अनुभूतः। संयुक्तराज्यामेरिकादेशेन तावत् सुनामी इत्येतस्य प्रचण्डतरचक्रवातस्य सञ्चेतना अस्ति ख्यापिता। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी आभासीय माध्यमेन तृतीयस्य वाइस ऑफ ग्लोबल साउथ इत्येतस्य अर्थात् वैश्विक दक्षिण शिखर सम्मेलनस्य उद्घाटनसत्रं सम्बोधितवान्। वस्तुतः अफ्रीका एशिया लैटिन अमेरिकादीनां विकासशीलदेशाः ग्लोबल साउथ इति उच्यन्ते। एतेषां देशानां राष्ट्राध्यक्षाः शासनाध्यक्षाः वा एतस्मिन् सम्मेलनविशेषे प्रतिभागितां वहितवन्तः। अत्र अवसरे प्रधानमन्त्रिणा मोदिना वर्तमानसमये विश्वस्य समक्षं यानि आह्वानानि सन्ति तेषाम् उल्लेखः कृतः। प्रधानमन्त्रिणा उक्तं यत् गतशताब्द्याः संस्थाः सङ्घटनानि च वर्तमानविश्वस्य आह्वानानां सामुख्यार्थम् असामर्थ्यं भजन्ते इति। परं वर्तमानकाले वैश्विकदक्षिणस्य देशानाम् एकीकरणस्य आवश्यकता अस्ति इत्यपि प्रधानमन्त्रिणा अत्र निरूपितम्। पिछली सदी में बने ग्लोबल गवर्नेंस और फाइनेंशियल इंस्टीट्यूशंस इस सदी की चुनौतियों से लड़ने में असमर्थ रहे हैं। फ्रेंड्स, यह समय की मांग है कि ग्लोबल साउथ के देश एकजुट होकर एक स्वर में एक साथ खड़े रहकर एक दूसरे की ताकत बने। प्रधानमंत्री वैश्विक दक्षिणे आंकिकीय सार्वजनिक संरचनायां त्वरायै सामाजिक प्रभावनिधेः स्थापनायाः च उल्लेखं कृतवान्। प्रधानमन्त्रिणा उक्तं यत् एतदर्थं भारतस्य प्रारम्भिकं योगदानं $25 मिलियन मितराशिः भवेत्। ग्लोबल साउथ में DPI में तेजी लाने के लिए हमने सोशल इम्पैक्ट फंड बनाया है। भारत इसमें $25 मिलियन का शुरुआती योगदान करेगा। फ्रेंड, हेल्थ सिक्योरिटी के लिए हमारा मिशन है वन वर्ल्ड वन हेल्थ और हमारा विजन है आरोग्य मैत्री यानी फ्रेंडशिप फॉर हेल्थ। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य अहमदाबादनगरे भारतम् आगतेभ्यः शरणार्थिभ्यः CAA इत्येतद् अन्तर्गतं नागरिकतां प्रदत्यात्। सः एतस्मिन् विषये सामाजिकान्तर्जालपटले X इत्यत्र संसूचितवान्। तेन तत्र लिखितम्
अहमदाबादनगरे भारते शरणार्थमागताः भ्रातरः भगिन्यश्च CAA इत्येतदन्तर्गतं नागरिकतां प्राप्स्यन्ति। प्रतिवेशिदेशेषु धार्मिकप्रताडनाकारणात् भारतमागताः शरणार्थिनः ये दशकेभ्यः अन्यायस्य सामुख्यं कुर्वन्ति स्म तेभ्यः मोदीप्रशासनं CAA इत्येतदन्तर्गतं नागरिकतां प्रदास्यति। एतेन ते सम्मानेन स्वजीवनं यापयिष्यन्ति। वॉइस ऑफ ग्लोबल साउथ इति वैश्विक दक्षिण शिखर सम्मेलनावधौ शिक्षामंत्री धर्मेन्द्र प्रधानः वैश्विक दक्षिणस्य शिक्षामन्त्रिणां सत्रं सम्बोधितवान्। सत्रे असौ उक्तवान् यत् शिक्षामाध्यमेन सततविकासस्य लक्ष्याणि प्राप्तुं शक्यन्ते। सहैव धर्मेन्द्र प्रधानः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे 20-20 सम्बद्धा भारते राष्ट्रीय शिक्षानीतिः प्रस्तुता, यया भारतम् एतस्याः शताब्द्याः ज्ञानाधारिताम् अर्थव्यवस्थां प्रति अग्रसरमस्ति इति। विश्व स्वास्थ्य संघटनेन मंकी पॉक्स इत्येतत् संक्रमणम् अन्ताराष्ट्रियचिन्तायाः सार्वजनिक स्वास्थ्य आपत्कालकारकत्वेन घोषितमस्ति। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री JP नड्डा इत्यसौ एतन्निध्याय स्थितेः सज्जतानां च समीक्षां कृतवान्। उपवेशने मन्त्रालयस्य वरिष्ठाधिकारिणः सम्मिलिताः भवन्। उपवेशने निर्णयः एषः स्वीकृतः यत् रोगप्रसारस्थगनार्थं तदीय नियन्त्रणाय च अवधानतायाः केचन विशिष्टोपायाः समाचरिष्यन्ते इति। भारते अधुना यावत् मंकी पॉक्स संक्रमणस्य एकमपि प्रकरणं न समक्षम् आयातमस्ति। मंकी पॉक्स संक्रमणं प्रायः स्वयमेव सीमितं भवति। रोगिणः च साहाय्यप्रबन्धनेन एव स्वास्थ्यं प्राप्नुवन्ति इति अवधेयास्पदम्। केन्द्रीय स्वास्थ्य मंत्रालयेन चिकित्सकानां स्वास्थ्यकर्मिणां च सुरक्षां सुनिश्चेतुम् आश्वासनं प्रदत्तमस्ति। मंत्रालयेन चिकित्सकानां प्रतिनिधिमण्डलैः सह उपवेशनानन्तरं सर्वसम्भवपदक्षेपान् विधातुम् आश्वासितम्। सहैव स्वास्थ्यसम्बद्धव्यवसायिनां सुरक्षां च सुनिश्चेतुम् उपायान् कल्पयितुं च समितिः एका निर्मिता भवेत्। ततः उपवेशनावधौ एतदपि रेखाङ्कितं यत् स्वास्थ्यकर्मचारिणां सुरक्षायै 26 राज्यानि पूर्वमेव सम्बद्धविधिम् अभ्युपागच्छन् इति। बलात्कार हत्या प्रकरण विरुद्धं कोलकाता नगरे साम्प्रतं 7 दिनानि यावत् सभा प्रदर्शनाचरणेषु प्रतिबन्धादेशः विहितः अस्ति। अपरत्र सकले देशे चिकित्सकानां विरोधप्रदर्शनं जायमानमेव। भारतीय चिकित्सा संघेन पत्रं विलिख्य चिकित्सकानां सुरक्षाविषये प्रधानमन्त्री हस्तक्षेपार्थं प्रार्थितः। पत्रे पीडितायाः शोकसन्तप्त परिवाराय उचित सम्मानजनक साहाय्यराशिं प्रदातुमपि याचितमस्ति। प्रशिक्षणपरायाः चिकित्सकायाः बलात्कारस्य हत्यायाः च कोलकाता नगरीयं क्रूरं प्रकरणमाश्रित्य देशे सर्वत्र रोषाधिक्यमस्ति। एतस्य कुत्सितप्रकरणस्य विरोधं देशस्य समे अपि चिकित्सकाः कुर्वन्ति। ह्यः प्रभृति तावत् समग्रे अपि देशे चिकित्सकाः कार्यावरोधं विहितवन्तः। ध्यातव्यमस्ति यत् भारतीयचिकित्सासङ्घस्य समाह्वानानुगुणं देशे सर्वत्र एव आधुनिकचिकित्सा सौविध्यादिसेवाः 24 होराः यावत् पिहिताः जाताः। यद्यपि एतन्मध्ये आपत्कालिकसेवाः सञ्चालिताः एव, परं साधारण्यः शल्यक्रियादिसेवाः न सम्पादिताः। एषा एव कार्यसरणिः सर्वेषां राज्यानां विभिन्नभागस्थेषु चिकित्सालयेषु सर्वैः साक्षात् कृताः। कोलकाता बलात्कार हत्या प्रकरणे पश्चिमबंगालस्य ममता प्रशासने भारतीय जनता पार्टी इति दलम् अनारतम् आक्रामकमस्ति। भाजपा इत्येतद्दलीयः राष्ट्रीय प्रवक्ता शहजाद पूनावाला इत्यसौ सबलम् उक्तवान् यत् RG-कर इत्याख्ये चिकित्सालये दुष्कृत्यं विरुध्य ये चिकित्सकाः विरोधस्वरम् उत्थापितवन्तः तेषां स्थानान्तरणं जातम्। तेन भाजपा प्रवक्त्रा उक्तं यत् ममता प्रशासनस्य निर्णयः एषः तालिबान परप्रशासनस्य आदेशगतं साम्यमेव भजमानः अस्ति इति। बहुजन समाज पार्टी इत्येतस्य दलस्य प्रमुखा मायावती कोलकाता नगरे प्रशिक्षणपरायाः चिकित्सकायाः बलात्कार हत्या प्रकरणविषये ममता प्रशासनम् इण्डी संयुतिं च विनिन्दितवती। मायावती उक्तवती यत् पश्चिमबंगाले प्रशिक्षणपरायाः चिकित्सकायाः बलात्कार हत्या परे क्रूरे विषये समग्रः देशः चिन्तितः क्रुद्धः च। तथापि TMC इति प्रशासनं स्वरक्षणार्थं विषयमेतं धार्मिक राजनीतिकस्तरं प्रापयति इति धिक्।
मायावती उक्तवती यत् अपराधरतेभ्यः कठोरदण्डः पीडितपरिवाराय च न्यायः कथं प्रापणीयः इत्यस्मिन् विषये चिन्ता नूनम् आवश्यकी अस्ति। एतस्मिन् प्रकरणे चिकित्सकानां चिकित्साछात्राणां च विरोधप्रदर्शनं समुचितमेव यदि ये समर्थने वयं स्मः। परम् एतस्मिन् समये निर्धनरोगिणां चिकित्सां प्रति अवधानं दीयते चेत् उचिततरं भवेत्। परन्तु प्रशासनं चिकित्सालयानां चिकित्सकानां च सुरक्षायाः सम्मानस्य च विषये अपि विशेषावधानं नूनं दद्यात्। दर्शनं नूनं समग्रजीवनपद्धतिः एव। एतस्यां हि समग्रजीवनपद्धत्याम् आध्यात्मिकतायाः किं वा आध्यात्मिकपारिस्थितिक्याः अपि माहात्म्यम् अधिकाधिकम् अवगन्तुं शक्यमेव। एतदेव दर्शनमाहात्म्यं सर्वतः अङ्गीकृत्य आयोज्यते विश्वदर्शनसम्मेलनम्। एतस्मिन् क्रमे च सम्मेलनमेतत् 25क्रमिकमासीत्। यदीयम् आयोजनम् इटलीदेशस्य रोमनगर्यां नातिचिरमेव जातम्। एतस्मिन् हि विश्वदर्शनसम्मेलने चर्चासत्रमपि एकं विशिष्टम् अनुष्ठीयते, यत्र एतस्मिन् क्रमे अक्षरपुरुषोत्तमदर्शनम् आश्रित्य आध्यात्मिकपारिस्थितिकी विषये विशेषतः चर्चितं जातम्। महामहोपाध्यायः स्वामी भद्रेशदासः तावत् तत्र एतस्मिन् विषये विशिष्य सर्वान् प्रबोधितवान्। Spiritual ecology is an emerging field of study that combines three individual disciplines for formal investigation: ecology, science, and religion. It explores the importance of the experimental spiritual dimension concerning our present ecological crisis. In the process, it catalyzes a re-examination and reassessment of our underlying attitudes and beliefs about the environment through a lens of religious philosophy. भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना इत्यादि विलिखितैः सन्देशैः सह आगरानगरस्य विद्यालयीयाः महाविद्यालयीयाः च छात्राः संस्कृतां शोभायात्रां समायोजितवन्तः। वस्तुतः एषु दिवसेषु सर्वत्र संस्कृतसप्ताहोत्सवः आचर्यमाणः अस्ति। तावत् आगरानगरस्य एतैः छात्रैः उच्चोद्घोषपुरस्सरं संस्कृतं प्रति समेषाम् अपि अवधानं समाकृष्टम्। संस्कृतशोभायात्रायां हि एतस्याम् आगरानगरस्य सरस्वती विद्यालयस्य सेण्ट् जॉन् इत्याख्यस्य महाविद्यालयस्य वैकुण्ठीदेवी कन्या महाविद्यालयस्य च 77,100 छात्राः भागं गृहीतवन्तः। आगरानगरे समायोजिता एषा शोभायात्रा संस्कृतभाषां प्रति जागरूकता संवर्धनार्थं समुपकल्पिता आसीत्। संस्कृतजागरूकतापरा शोभायात्रा एषा मेट्रोयानं यावत् दृष्टिं गता इति विशेषः। वार्तावल्याः समीक्षकाः अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् आसन्नप्रायं संस्कृतदिवसावसरम् अभिलक्ष्य वार्तावल्याः नवाङ्कस्य पुनः प्रसारणम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् प्रातः 7:30 भवन्तः द्रष्टुं शक्नुवन्ति। एतेन सह एव वार्ता संस्करणमधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। लघुमित्रं प्रशस्यते। रिक्शा चालकोऽपि सः मया किं वक्तुम् इष्यते सः अवगच्छति स्म। गृहे गृहे